स्मृतेष्टो विष्णु सूर्यविष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ आपः पुनन्तु पृथिवीं पूता पुनादुमां पुनन्तु ब्रह्मणस्पते ब्रह्मपूता पुनादुमाम् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् गोविंद गोविंद हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं गोविंद गोविंद महावः तां महावः जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयं गामस्त्वं पुरुषानहम् अस्वपूर्वामृतमध्यामस्तिरादप्रमोदिनी श्रियं देवीमुपक्तये श्रीर्मा देवी स्मितां आर्द्रां दुरन्तीं धृतां दर्पयन्तीं पद्मे स्थितां पद्म